ओं श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृतिबन्धोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन्प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। अस्य दशमस्य पाठस्य आरम्भे अस्माभिः तावत् तत्र सनिमन्तर्धभ्रश्चदम्भुश्रुयोरुणभरज्ञपिसनान् इति सूत्रान्तर्गतत्वेन ऊर्णुञ् इति धातुगतः विशेषः पठितः। तत्र विगतपाठे ऊर्णुनूष इति सन्नन्तस्य धातोः इडभावपक्षे यानि रूपाणि आरब्धानि तेषां रूपाणां विशेषः पठितः। नाम तानि सर्वाणि रूपाणि सर्वेषु अपि लकारेषु उक्तानि। इटः पक्षे तत्र विभाषोर्णोः इति विकल्पं पुरस्कृत्य सनः ङित्वविकल्पत्वात् ऊर्णुनु विशति इति एकं रूपं, ङित्पक्षे ङिदभावपक्षे गुण अवादेशे च सति ऊर्णुन विशति इति च अपरं रूपं तत्र पठितम्। ऊर्णुनु विशति ऊर्णुन विशति इत्यत्र भेदः स्फुटः लक्षितः। ततश्च तत्र अत्र विशिष्टाः केचन सैद्धान्तिकाः विषयाः अपि चर्चिताः। तत्रोक्तं न च परत्वात् गुणावादेशयोः सतोः अभ्यासे उकारो न श्रूयेत इति वाच्यं। नाम एवं वक्तव्यं। कुतः द्विर्वचने च इति सूत्रेण द्वित्वे कर्तव्ये स्थानिरूपातिदेशादेशनिषेधात् वा। नाम द्विर्वचने च इत्यस्य प्राचीननव्यमतभेदेन सूत्रार्थकरणे भेदः दृश्यते। उभाभ्यां सूत्राभ्यां लक्ष्यसिद्धिस्तु समानैव इति तत्र पठितम्। ततः अग्रे उक्तं न च सन्नन्तस्य द्वित्वं प्रति कार्यत्वात् निमित्तता कथमिति वाच्यं। यदि तस्य निमित्तता एव न स्यात् तर्हि दुर्वचने च इत्यपि प्रसङ्गः कुतः इति चेत् कार्यमनुभवन् हि कार्ये निमित्ततया नार्ष्यते न त्वननुभवन्नपि। प्रकृते अननुभवन् नास्ति इति कृत्वा तस्य नाम प्रकृते सन्नन्तस्य द्वित्वं प्रति कार्यत्वात् निमित्तता अस्ति एव इति तत्र प्रतिपादितं। न च सन् इह द्वित्वम् अनुभवति इत्युक्तं, परन्तु अजादेर्द्वितीयस्य इति कारणात् क्षन्तव्यः एकाचोदयप्रथमः एवम् अजादेर्द्वितीयस्य द्वितीयः एकादेव तत्र नाम द्वित्वं प्राप्नोति। सन् तु द्वित्वं न प्राप्नोति, द्वित्वं नानुभवति इति भावः। इति अयं विशेषः विस्तरेण गते पाठे सप्रक्रियम् अस्माभिः पठितः। ततः तत्र सनिमन्तर्ध इति सूत्रे अग्रे भृञ् इति यः धातुः तदीयानि रूपाणि अस्माभिः अनिट् पक्षे उक्तानि बुभूर्षति इत्यादीनि। इटः पक्षे तु रूपाणि सन्ति तत्र वक्तव्यानि। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ननु ऊर्णु इस इति सन्नन्तस्य द्वित्वरूपकार्यभाक्त्वेन तदन्तर्गतस्य इस इत्यस्यापि कार्यत्वान्न द्वित्वनिमित्तत्वं न हि कार्ये निमित्ततया आश्रीयते इत्युक्तेः तथा च द्वित्वे कर्तव्ये द्वित्वनिमित्ताच्च परकादेशस्य क्रियमाणो निषेधः कथमिह गुणस्य प्रसज्यते इत्याशङ्क्य निराकरोति न च सन्नन्तस्येति।
कार्यमनुभवन्निति अत्र व्याख्यानमेव शरणं न चेह सन्निति किन्तु नुशब्द इत्यर्थः। बुभूर्षति सनिमन्तेति इडभावपक्षे भ्रूस इति स्थिते अध्यन इति दीर्घे उदोष्ठ्यपूर्वस्य इत्युत्वे रपरत्वे उत्तरखण्डस्य हलि च इति दीर्घः सनः कित्वान्न गुण इति भावः इति तत्र उक्तम्। नाम एतावत्पर्यन्तः व्याख्यागतः भागः तत्र प्रवृत्तः। इदानीम् अयम् अस्मत्क्रमे दशमः पाठः तत्र सन्प्रकरणस्य अस्य प्रवृत्तः। अधुना तावत् अस्मत्क्रमे सन्प्रकरणस्यास्य अग्रिमः 11 पाठः आरब्धो भवति। तत्र भृञ इति धातोः इडभावपक्षे रूपाणि वक्तव्यानि सन्ति। तत्र व्याख्याता कथयति इट्पक्षे आह बिभरिषति इति कथयति। भ्रूस् ईसा इति स्थिते द्वित्वे उरदत्वे रपरत्वे हलादिशेषे अभ्यासस्य अत इत्वे उत्तरखण्डस्य गुणैरपरत्वम् इति भावः। समीचीनम्। अतः अत्र रूपाणि अधुना वयं वदामः। तत्र लटि परस्मैपदपक्षे बिभरिषति बिभरिषतः बिभरिषन्ति बिभरिषसि बिभरिषथः बिभरिषथ बिभरिषामि बिभरिषावः बिभरिषामः। लिटि बिभरिषते क्षन्तव्य आत्मनेपदपक्षे लटि बिभरिषते बिभरिषेते बिभरिषन्ते बिभरिषसे बिभरिषेथे बिभरिषध्वे बिभरिषे बिभरिषावहे बिभरिषामहे। लिटि परस्मैपदपक्षे बिभरिषाञ्चकार बिभरिषाञ्चक्रतुः बिभरिषाञ्चक्रुः बिभरिषाञ्चक्र नैव बिभरिषाञ्चकर्थ बिभरिषाञ्चक्रतुः बिभरिषाञ्चक्र बिभरिषाञ्चकार बिभरिषाञ्चकर बिभरिषाञ्चकृव बिभरिषाञ्चकृम। भुवि लिटि बिभरिषां बभूव बिभरिषां बभूवतुः बिभरिषां बभूवुः बिभरिषां बभूविथ बिभरिषां बभूवथुः बिभरिषां बभूव बिभरिषां बभूव बिभरिषां बभूविव बिभरिषां बभूविम। असि लिटि बिभरिषामास बिभरिषामासतुः बिभरिषामासुः बिभरिषामासिथ बिभरिषामासथुः बिभरिषामास बिभरिषामास बिभरिषामासिव बिभरिषामासिम। लिटि आत्मनेपदपक्षे बिभरिषाञ्चक्रे बिभरिषाञ्चक्राते बिभरिषाञ्चक्रिरे बिभरिषाञ्चकृषे बिभरिषाञ्चक्राथे बिभरिषाञ्चकृध्वे बिभरिषाञ्चक्रे बिभरिषाञ्चकृवहे बिभरिषाञ्चकृमहे। ततः लुटि बिभरिषिता बिभरिषितारौ बिभरिषितारः बिभरिषितासि बिभरिषितास्थः बिभरिषितास्थ बिभरिषितास्मि बिभरिषितास्वः बिभरिषितास्मः। आत्मनेपदपक्षे बिभरिषिता बिभरिषितारौ बिभरिषितारः बिभरिषितासे बिभरिषितासाथे बिभरिषिताध्वे बिभरिषिताहे बिभरिषितास्वहे बिभरिषितास्महे। लृटि परस्मैपदपक्षे बिभरिषिष्यति बिभरिषिष्यतः बिभरिषिष्यन्ति बिभरिषिष्यसि बिभरिषिष्यथः बिभरिषिष्यथ बिभरिषिष्यामि बिभरिषिष्यावः बिभरिषिष्यामः। आत्मनेपदपक्षे बिभरिषिष्यते बिभरिषिष्येते बिभरिषिष्यन्ते बिभरिषिष्यसे बिभरिषिष्येथे बिभरिषिष्यध्वे बिभरिषिष्ये बिभरिषिष्यावहे बिभरिषिष्यामहे। लोटि परस्मैपदपक्षे बिभरिषतु बिभरिषतात् बिभरिषतां बिभरिषन्तु बिभरिष बिभरिषतात् बिभरिषतं बिभरिषत बिभरिषाणि बिभरिषाव बिभरिषाम। आत्मनेपदपक्षे बिभरिषतां बिभरिषेतां बिभरिषन्तां बिभरिषस्व बिभरिषेथां बिभरिषध्वं बिभरिषै बिभरिषावहै बिभरिषामहै। लङि परस्मैपदपक्षे अबिभरिषत् अबिभरिषताम् अबिभरिषन् अबिभरिषः अबिभरिषतम् अबिभरिषत अबिभरिषम् अबिभरिषाव अबिभरिषाम।
आत्मनेपदपक्षे अबिभरिषता अबिभरिषेताम् अबिभरिषन्त अबिभरिषथाः अबिभरिषेथाम् अबिभरिषध्वम् अबिभरिषे अबिभरिषावहे वहि अबिभरिषामहि। विधिलिङ्गि परस्मैपदपक्षे बिभरिषेत् बिभरिषेतां बिभरिषेयुः बिभरिषेः बिभरिषेतं बिभरिषेत बिभरिषेयं बिभरिषेव बिभरिषेम। ततः आत्मनेपदपक्षे बिभरिषेत बिभरिषेयातां बिभरिषेरन् बिभरिषेथाः बिभरिषेयाथां बिभरिषेध्वम् बिभरिषेय बिभरिषेवहि बिभरिषेमहि। आश्रितलिङ्गे परस्मैपदपक्षे बिभरिष्यात् बिभरिष्यास्तां बिभरिष्यासुः बिभरिष्याः बिभरिष्यास्तं बिभरिष्यास्त बिभरिष्यासं बिभरिष्यास्व बिभरिष्यास्म। आत्मनेपदपक्षे बिभरिशिशिष्ट बिभरिशिशियास्तां बिभरिशीरन् बिभरिशिशिष्ठाः बिभरिशिशियास्तां बिभरिशिशीढ्वम् बिभरिशिशीय बिभरिशिशीवहि बिभरिशिशीमहि। ततः लुङि परस्मैपदपक्षे अबिभरिषीत् अबिभरिशिष्टाम् अबिभरिशिशुः अबिभरिषीः अबिभरिशिष्टम् अबिभरिशिष्टा अबिभरिशिषम् अबिभरिशिष्व अबिभरिशिष्म। आत्मनेपदपक्षे अबिभरिशिष्टा अबिभरिशिषाताम् अबिभरिशिषत अबिभरिशिष्ठाः अबिभरिशिषाथाम् अबिभरिशिढ्वम् अबिभरिशिषि अबिभरिशिष्वहि अबिभरिशिष्महि इति इमानि रूपाणि भवन्ति। लृङि परस्मैपदपक्षे अबिभरिशिष्यत् अबिभरिशिष्यताम् अबिभरिशिष्यन् अबिभरिशिष्यः अबिभरिशिष्यतम् अबिभरिशिष्यत अबिभरिशिष्यम् अबिभरिशिष्याव अबिभरिशिष्याम इति च लृङि रूपाणि भवन्ति। इदानीम् अग्रे कोऽयं तत्र विशेषः अस्ति उच्यमानः तं विशेषं वयं पश्यामः। अग्रे व्याख्याता कथयति ज्ञपिः पुगन्तो मितसंज्ञक् इति मूले पश्यन्तु। ज्ञपिः पुगन्तः मितसंज्ञकः पकारान्तश्चौरादिकश्च नाम द्विविधं तत्र धातुं वयं द्रष्टुं शक्नुमः इति भावः। एवं खलु तत्र ज्ञपिः पुगन्तः नाम कोऽर्थः व्याख्याता कथयति सनिवन्तर्ध इति सूत्रे गृह्यते इति भावः। नाम तत्र सूत्रमस्ति खलु यद् पठ्यमानमेव अस्ति इडविकल्पविधायकं सनिवन्तर्धभ्रश्चदम्भू श्रिश्रुयोर्णभरज्ञपि सना ज्ञप् इति अस्ति खलु वा न। अतः प्रकृते किमुच्यते चेत् एकस्तु पुगन्तः पुक् कस्मात् भवति आदन्तात् भवति। केन भवति तत्र अर्तिह्रीव्लीरि क्नुईक्ष्णायतां पुगुणौ इत्यनेन भवति पुङ्णौ इत्यनेन भवति। एवं खलु। अतः तदेव कथयति मारणतोषणनिशामनेषु ज्ञा इति घटादौ। ततः हेतुमण्णौ पुकि घटादित्वेन मित्वात् उपधाहरस्वे ज्ञपि ण्यन्तः गृह्यते इत्यर्थः। अपि च तत्र मूले उक्तं खलु किं पकारान्तश्चौरादिकः पकार नाम ज्ञपमिच्छा इति यः स्वतः पकारान्तः पठितः चुरादौ न तु पुगन्तः सोऽपि सनिवन्तर्धिसूत्रे गृह्यते इत्यर्थः इति विशेषः। समीचीनम्। अग्रे कथयति आं तर्हि द्विविधोऽपि धातुः अत्र गृहीतः खलु। मूले उच्यते इडभावे इको झल्। आं तत्र कथयति इडभावे व्याख्याता कथयति उभयविधादपि ण्यन्तात् उभयविधः अपि अत्र ण्यन्तः गृह्यते। ज्ञपि इत्यस्मात् सनि इडभावे णेः परस्य सनः इकोझल् इति कित्वाण्णेर्गुणो नेत्यर्थः। नमणेः गुणः न भवति इति भावः। सम्यक् तदेव उक्तं तदेव इको न इडभावे इको झल् इति कित्वान्न गुणः इति भावः।
सम्यक्। तर्हि किमायातम् अग्रे कथं व्याख्यातं णेर्लोपे सति अचो भावान्न दीर्घ इति भावः नाम णेर्लोपः जातः तर्हि अच अन्ते न लभ्यते कृत्वा दीर्घो न भवति इति वा न वा। तर्हि भावान्न दीर्घ इति भावः एवं खलु तदेव कथयति मूले अध्यनगमांसनि इति दीर्घः परत्वान् निलोपेन बाध्यते नाम निलोपः आदौ अत्र प्रवर्तते इति भावः एवं खलु। ततः किम् अग्रे कथयति आज्ञपृधामीत् इति ईत् अत्र यः ज्ञप् इत्यत्र अकारः अस्ति तस्य स्थाने ईत् इति भवति खलु तदेव तस्य उदाहरणम् अधुना अस्माभिः पठ्यमानं वर्तते आब्जं पृधामित् इति यत् सूत्रम् अस्माभिः पूर्वम् आरब्धमासीत्। कथयति तथा च ज्ञीप् इत्यस्य द्वित्वे हलादिशेषे अत्र लोपोऽभ्यासस्य इत्यभ्यासलोपे तर्हि द्वित्वं जातं ज्ञीप् ञीप् स खलु अत्र लोपोऽभ्यास अभ्यासलोपः ज्ञीप् स परिनिष्ठितमाः ज्ञीप् सति नाम सन्नन्तः धातुः अत्र कः सिद्धः भवति ज्ञीप्सा इति एवं खलु। अस्य रूपाणि वदामः लटि परस्मैपदपक्षे उभयपदित्वं भवति णिचश्च इति ज्ञीप्सति ज्ञीप्सतः ज्ञीप्सन्ति ज्ञातुम् इच्छति एवं खलु एतादृशः अर्थः अत्र बोध्यः ज्ञापयितुम् इच्छति इति भवेत् यतोहि ण्यन्तम् अपि अस्ति खलु अत्र ण्यन्तत्वम् अस्ति अतः आम् तर्हि तत्र आम् ज्ञीप्सति ज्ञीप्सतः ज्ञीप्सन्ति ज्ञीप्ससि ज्ञीप्सथः ज्ञीप्सथः ज्ञीप्सामि ज्ञीप्सावः ज्ञीप्सामः आत्मनेपदपक्षे ज्ञीप्सते ज्ञीप्सेते ज्ञीप्सन्ते ज्ञीप्ससे ज्ञीप्सेते ज्ञीप्सध्वे ज्ञीप्से ज्ञीप्सावहे ज्ञीप्सामहे लिटि तत्र परस्मैपदपक्षे ज्ञीप्साञ्चकार ज्ञीप्साञ्चक्रतुः ज्ञीप्साञ्चक्रुः ज्ञीप्साञ्चकर्थ ज्ञीप्साञ्चक्रतुः ज्ञीप्साञ्चक्र ज्ञीप्साञ्चकार ज्ञीप्साञ्चकर ज्ञीप्साञ्चकृव ज्ञीप्साञ्चकृम। ततः आत्मनेपदपक्षे नैव भुविलिटि ज्ञीप्सां बभूव ज्ञीप्सां बभूवतुः ज्ञीप्सां बभूवुः ज्ञीप्सां बभूविथ ज्ञीप्सां बभूवथुः ज्ञीप्सां बभूव ज्ञीप्सां बभूव ज्ञीप्सां बभूविव ज्ञीप्सां बभूविम। ततः अग्रे असिलिटि ज्ञीप्सामास ज्ञीप्सामासतुः ज्ञीप्सामासुः ज्ञीप्सामासिथ ज्ञीप्सामासथुः ज्ञीप्सामास ज्ञीप्सामास ज्ञीप्सामासिव ज्ञीप्सामासिम। आत्मनेपदपक्षे ज्ञीप्साञ्चक्रे ज्ञीप्साञ्चक्राते ज्ञीप्साञ्चक्रिरे ज्ञीप्साञ्चकृषे ज्ञीप्साञ्चक्राथे ज्ञीप्साञ्चकृड्वे ज्ञीप्साञ्चक्रे ज्ञीप्साञ्चकृवहे ज्ञीप्साञ्चकृमहे। लुटि परस्मैपदपक्षे ज्ञीप्सिता ज्ञीप्सितारौ ज्ञीप्सितारः ज्ञीप्सितासि ज्ञीप्सितास्थः ज्ञीप्सितास्था ज्ञीप्सितास्मि ज्ञीप्सितास्वः ज्ञीप्सितास्मः। आत्मनेपदपक्षे ज्ञीप्सितासे ज्ञीप्सितासाथे ज्ञीप्सिताध्वे ज्ञीप्सिताहे ज्ञीप्सितास्वहे ज्ञीप्सितास्म नैव ज्ञीप्सिता ज्ञीप्सितारौ ज्ञीप्सितारः ज्ञीप्सितासे ज्ञीप्सितासाथे ज्ञीप्सिताध्वे ज्ञीप्सिताहे ज्ञीप्सितास्वहे ज्ञीप्सितास्महे। लृटि परस्मैपदपक्षे ज्ञीप्सिष्यति ज्ञीप्सिष्यतः ज्ञीप्सिष्यन्ति ज्ञीप्सिष्यसि ज्ञीप्सिष्यथः ज्ञीप्सिष्यथः ज्ञीप्सिष्यामि ज्ञीप्सिष्यावः ज्ञीप्सिष्यामः। आत्मनेपदपक्षे ज्ञीप्सिष्यते ज्ञीप्सिष्येते ज्ञीप्सिष्यन्ते ज्ञीप्सिष्यसे ज्ञीप्सिष्येथे ज्ञीप्सिष्यध्वे ज्ञीप्सिष्ये ज्ञीप्सिष्यावहे ज्ञीप्सिष्यामहे। लोटि परस्मैपदपक्षे ज्ञीप्सतु ज्ञीप्सतात् ज्ञीप्सतां ज्ञीप्सन्तु ज्ञीप्स ज्ञीप्सतात् ज्ञीप्सतं ज्ञीप्सता ज्ञीप्सानि ज्ञीप्साव ज्ञीप्साम। आत्मनेपदपक्षे ज्ञीप्सतां ज्ञीप्सेतां ज्ञीप्सन्तां ज्ञीप्सस्व ज्ञीप्सेथां ज्ञीप्सध्वं ज्ञीप्सै ज्ञीप्सावहै ज्ञीप्सामहै। ततः
लङि परस्मैपदपक्षे अज्ञीप्सत् अज्ञीप्सताम् अज्ञीप्सन् अज्ञीप्सः अज्ञीप्सतम् अज्ञीप्सता अज्ञीप्सम् अज्ञीप्साव अज्ञीप्साम आत्मनेपदपक्षे अज्ञीप्सता अज्ञीप्सेताम् अज्ञीप्सन्ता अज्ञीप्सथाः अज्ञीप्सेथाम् अज्ञीप्सध्वम् अज्ञीप्से अज्ञीप्सावहि अज्ञीप्सामहि विधिलिङ्गिपरस्मैपदपक्षे ज्ञीप्से ज्ञीप्सेतां ज्ञीप्सेयुः ज्ञीप्सेः ज्ञीप्सेतं ज्ञीप्सेता ज्ञीप्सेयं ज्ञीप्सेव ज्ञीप्सेम आत्मनेपदपक्षे विधिलिङ्गि ज्ञीप्सेता ज्ञीप्सेयातां ज्ञीप्सेरन् ज्ञीप्सेथाः ज्ञीप्सेयाथां ज्ञीप्सेध्वं ज्ञीप्सेय ज्ञीप्सेवहि ज्ञीप्सेमहि आशीर्लिङ्गे परस्मैपदपक्षे ज्ञीप्स्यात् ज्ञीप्स्यास्तां ज्ञीप्स्यासुः ज्ञीप्स्याः ज्ञीप्स्यास्तं ज्ञीप्स्यास्ता ज्ञीप्स्यासं ज्ञीप्स्यास्व ज्ञीप्स्यास्म आत्मनेपदपक्षे ज्ञीप्सिशीष्टज्ञीप्सिषीयास्तां ज्ञीप्सिषीरन् ज्ञीप्सिशीष्ठाः ज्ञीप्सिषीयास्तां ज्ञीप्सिषीध्वं ज्ञीप्सिषीय ज्ञीप्सिषीवहि ज्ञीप्सिषीमहि ततः लुङि परस्मैपदपक्षे अज्ञीप्सीत् अज्ञीप्सिष्टाम् अज्ञीप्सिषुः अज्ञीप्सीः अज्ञीप्सिष्टम् अज्ञीप्सिष्टा अज्ञीप्सिषम् अज्ञीप्सिष्व अज्ञीप्सिष्म आत्मनेपदपक्षे अज्ञीप्सिष्टा अज्ञीप्सिषाताम् अज्ञीप्सिषता अज्ञीप्सिष्ठाः अज्ञीप्सिषाथाम् अज्ञीप्सिध्वम् अज्ञीप्सिषि अज्ञीप्सिष्वहि अज्ञीप्सिष्महि लृङि परस्मैपदपक्षे अज्ञीप्सिष्यत् अज्ञीप्सिष्यताम् अज्ञीप्सिष्यन् अज्ञीप्सिष्यः अज्ञीप्सिष्यतम् अज्ञीप्सिष्यता अज्ञीप्सिष्यम् अज्ञीप्सिष्याव अज्ञीप्सिष्याम आत्मनेपदपक्षे अज्ञीप्सिष्यता अज्ञीप्सिष्येताम् अज्ञीप्सिष्यन्त अज्ञीप्सिष्यथाः अज्ञीप्सिष्येथाम् अज्ञीप्सिष्यध्वम् अज्ञीप्सिष्ये अज्ञीप्सिष्यावहि अज्ञीप्सिष्यामहि अग्रे कथयति इट्पक्षे आह जिज्ञपयिषतीति मूले अस्ति खलु तत्र एवं जिज्ञपयिषति इत्येव अस्ति खलु एवं तर्हि तत्र नाम गुणादिकं भवेत् इति किल नाम तद् ज्ञपि इति भवति खलु सन् ज्ञपि सन् इडागमः सनिवन्तर्धित्यादिनः ज्ञपि इसा एवं खलु ततः प्रकृते णिर्णिटि इत्यस्य तु प्रवृत्तिः न भवति यतोहि अनिडादु आर्धधातुके परतः एव अत्र तु अनिडादित्वं सनः नास्ति खलु अतः ज्ञपि इस इत्यवस्थायां गुणः ज्ञपि इत्यत्र इकारस्य णिजरूपस्य गुणः ज्ञपे इस अवादेशः ज्ञपयिस षत्वे च तर्हि ज्ञपयिष इति भवति ततः आम् तत्र ज्ञपयिष ज्ञाप वस्तुतः ज्ञाप ज्ञाप अय ज्ञपय इति खलु जातं तर्हि एकाचो द्वे प्रथमस्य अजादेर्द्वितीय एकाचो द्वे प्रथमस्य इत्यनेन ज्ञ इत्यस्य द्वित्वं भवति प्रथमस्य एकाचः द्वित्वं भवति एवं खलु तर्हि ज्ञपयिष नैव ज्ञ पै ज्ञ तत्र प अय इ स एवं खलु हलादिशेषः जी न ज ज्ञ ज ज्ञप् अय इस सन्यतः जि ज्ञप् अय इस जिज्ञपयिस षत्वं जिज्ञपयिषत् इति सन्नन्तः धातुः सिद्धः भवति समीचीनम् अत्रापि उभयपदित्वं णिचश्च इत्यनेन उभयपदित्वं भवति अतः पूर्वोत्सनः इति नियमेन प्रकृतेपि उभयपदित्वं भविष्यति लटि परस्मैपदपक्षे
जिज्ञपयिषति जिज्ञपयिषतः जिज्ञपयिषन्ति जिज्ञपयिषसि जिज्ञपयिषथः जिज्ञपयिषधः जिज्ञपयिषामि जिज्ञपयिषावः जिज्ञपयिषामः आत्मनेपदपक्षे जिज्ञपयिषते जिज्ञपयिषयते जिज्ञपयिषन्ते जिज्ञपयिषसे जिज्ञपयिषेथे जिज्ञपयिषध्वे जिज्ञपयिषे जिज्ञपयिषावहे जिज्ञपयिषामहे। ततः लिटि परस्मैपदपक्षे जिज्ञपयिषाञ्चकार जिज्ञपयिषाञ्चक्रुतुः जिज्ञपयिषाञ्चक्रुः जिज्ञपयिषाञ्चकर्थ जिज्ञपयिषाञ्चक्रुतुः जिज्ञपयिषाञ्चक्र जिज्ञपयिषाञ्चकार जिज्ञपयिषाञ्चकर जिज्ञपयिषाञ्चकृव जिज्ञपयिषाञ्चकृम। भूलिटि जिज्ञपयिषां बभूव जिज्ञपयिषां बभूवतुः जिज्ञपयिषां बभूवुः जिज्ञपयिषां बभूविथ जिज्ञपयिषां बभूवथुः जिज्ञपयिषां बभूव जिज्ञपयिषां बभूविव जिज्ञपयिषां बभूविव जिज्ञपयिषां बभूविम। असिडिटि जिज्ञपयिषामास जिज्ञपयिषामासतुः जिज्ञपयिषामासुः जिज्ञपयिषामासिथ जिज्ञपयिषामासथुः जिज्ञपयिषामास जिज्ञपयिषामास जिज्ञपयिषामासिव जिज्ञपयिषामासिम। ततः लिटि परस्मैपद नाम आत्मनेपदे लिटि जिज्ञपयिषाञ्चक्रे जिज्ञपयिषाञ्चक्राते जिज्ञपयिषाञ्चक्रिरे जिज्ञपयिषाञ्चक्रुषे जिज्ञपयिषाञ्चक्राथे जिज्ञपयिषाञ्चक्रुड्वे जिज्ञपयिषाञ्चक्रे जिज्ञपयिषाञ्चक्रिवहे जिज्ञपयिषाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे जिज्ञपयिषिता जिज्ञपयिषितारौ जिज्ञपयिषितारः जिज्ञपयिषितासि जिज्ञपयिषितास्थः जिज्ञपयिषितास्थ जिज्ञपयिषितास्मि जिज्ञपयिषितास्वः जिज्ञपयिषितास्मः। आत्मनेपदपक्षे जिज्ञपयिषिता जिज्ञपयिषितारौ जिज्ञपयिषितारः जिज्ञपयिषितासि जिज्ञपयिषितासे जिज्ञपयिषितासाथे जिज्ञपयिषिताध्वे जिज्ञपयिषिताहे जिज्ञपयिषितास्महे जिज्ञपयिषितास्महे। ततः लृटि परस्मैपदपक्षे जिज्ञपयिषिष्यति जिज्ञपयिषिष्यतः जिज्ञपयिषिष्यन्ति जिज्ञपयिषिष्यसि जिज्ञपयिषिष्यथः जिज्ञपयिषिष्यथ जिज्ञपयिषिष्यामि जिज्ञपयिषिष्यावः जिज्ञपयिषिष्यामः। आत्मनेपदपक्षे जिज्ञपयिषिष्यते जिज्ञपयिषिष्येते जिज्ञपयिषिष्यन्ते जिज्ञपयिषिष्यसे जिज्ञपयिषिष्येथे जिज्ञपयिषिष्यध्वे जिज्ञपयिषिष्ये जिज्ञपयिषिष्यावहे जिज्ञपयिषिष्यामहे। लोटि जिज्ञपयिषतु जिज्ञपयिषतात् जिज्ञपयिषतां जिज्ञपयिषन्तु जिज्ञपयिषत् जिज्ञपयिष जिज्ञपयिषत्तात् जिज्ञपयिषतं जिज्ञपयिषत जिज्ञपयिषाणि जिज्ञपयिषाव जिज्ञपयिषाम। आत्मनेपदपक्षे जिज्ञपयिषतां जिज्ञपयिषयतां जिज्ञपयिषन्तां जिज्ञपयिषस्व जिज्ञपयिषयथां जिज्ञपयिषध्वं जिज्ञपयिषै जिज्ञपयिषावहै जिज्ञपयिषामहै। दृङि परस्मैपदपक्षे अजिज्ञपयिषत् अजिज्ञपयिषतां लङि लङि परस्मैपदपक्षे अजिज्ञपयिषत् अजिज्ञपयिषताम् अजिज्ञपयिषन् अजिज्ञपयिषः अजिज्ञपयिषतम् अजिज्ञपयिषत अजिज्ञपयिषम् अजिज्ञपयिषाव अजिज्ञपयिषाम। आत्मनेपदपक्षे अजिज्ञपयिषत अजिज्ञपयिषयताम् अजिज्ञपयिषन्त अजिज्ञपयिषथाः अजिज्ञपयिषयथाम् अजिज्ञपयिषध्वम् अजिज्ञपयिषे अजिज्ञपयिषावहि अजिज्ञपयिषामहि। ततः विधिलिङ्गि परस्मैपदपक्षे
जिज्ञपयिषे जिज्ञपयिषेतां जिज्ञपयिषेयुः जिज्ञपयिषेः जिज्ञपयिषेतं जिज्ञपयिषेत जिज्ञपयिषेयं जिज्ञपयिषेव जिज्ञपयिषेम आत्मनेपदपक्षे जिज्ञपयिषेत जिज्ञपयिषेयातां जिज्ञपयिषेरन् जिज्ञपयिषेथाः जिज्ञपयिषेयाथां जिज्ञपयिषेध्वम् जिज्ञपयिषेय जिज्ञपयिषेवहि जिज्ञपयिषेमहि ततः आशीलिङ्गे परस्मैपदपक्षे जिज्ञपयिष्यात् जिज्ञपयिष्यास्तां जिज्ञपयिष्यासुः जिज्ञपयिष्याः जिज्ञपयिष्यास्तं जिज्ञपयिष्यास्ता जिज्ञपयिष्यास्व जिज्ञपयिष्यासं जिज्ञपयिष्यास्व जिज्ञपयिष्यास्म आत्मनेपदपक्षे जिज्ञपयिषीषीष्ट जिज्ञपयिषीषीयास्तां जिज्ञपयिषीषीरन् जिज्ञपयिषीषीष्ठाः जिज्ञपयिषीषीयास्तां जिज्ञपयिषीषीढ्वम् जिज्ञपयिषीषीय जिज्ञपयिषीषीवहि जिज्ञपयिषीषीमहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे लुङ्लकारः भवति तस्य परस्मैपदपक्षे अजिज्ञपयिषीत् अजिज्ञपयिषीष्टाम् अजिज्ञपयिषीषुः अजिज्ञपयिषीः नैव अजिज्ञपयिषीषीः अजिज्ञपयिषीः अजिज्ञपयिषीष्टम् अजिज्ञपयिषीष्ट अजिज्ञपयिषीषि नैव अजिज्ञपयिषिष्म अजिज्ञपयिषिषम् अजिज्ञपयिषिष्व अजिज्ञपयिषिष्म सम्यक् आत्मनेपदपक्षे अजिज्ञपयिषिष्ट अजिज्ञपयिषिषाताम् अजिज्ञपयिषिषत अजिज्ञपयिषिष्ठाः अजिज्ञपयिषिषाथाम् अजिज्ञपयिषिढ्वम् अजिज्ञपयिषीय अजिज्ञपयिषीवहि क्षन्तव्य अजिज्ञपयिषिषि अजिज्ञपयिषिष्वहि अजिज्ञपयिषिष्महि इति लृङि अत्र रूपाणि ज्ञेयानि। ततः लृङि परस्मैपदपक्षे अजिज्ञपयिषिष्यत् अजिज्ञपयिषिष्यताम् अजिज्ञपयिषिष्यन् अजिज्ञपयिषिष्यः अजिज्ञपयिषिष्यतम् अजिज्ञपयिषिष्यत अजिज्ञपयिषिष्यम् अजिज्ञपयिषिष्याव अजिज्ञपयिषिष्याम सम्यक् आत्मनेपदपक्षे अजिज्ञपयिषिष्यत अजिज्ञपयिषिष्येताम् अजिज्ञपयिषिष्येरन् नैव अजिज्ञपयिषिष्यत अजिज्ञपयिषिष्येताम् अजिज्ञपयिषिष्यन्त मध्यमपुरुषे अजिज्ञपयिषिष्यथाः अजिज्ञपयिषिष्येथाम् अजिज्ञपयिषिष्यध्वम् अजिज्ञपयिषिष्ये अजिज्ञपयिषिष्यावहि अजिज्ञपयिषिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अधुना तत्र अन्तिमः धातुः सनिमन्तर्ध इत्यादिसूत्रे कः भवति इति चेत् सन् इति एवं खलु सन् वा कः वा कथमस्ति नैव सनिमन्तर्धः सनिमन्तर्धभ्रश्चदम्भुः श्रीश्रोणुवरज्ञां भरज्ञपि सनाम् इति खलु अस्ति। तदेव व्याख्याता कथयति सनधातोः सनि आह जनसनेत्यात्वमिति नकारस्य इति शेषः। परन्तु ततः पूर्वम् अन्योपि एकः विषयः उक्तः अस्ति खलु
अमितस्तु जिज्ञापयिषति इति अस्ति। अमितपि वर्तते खलु अयं धातुः। अस्मिन् विषये व्याख्यात्रा किमपि न उक्तं वा? उक्तमस्ति खलु, पश्यन्तु, बहु किमपि उक्तमस्ति, मया त्यक्तं तत्। आं कथयति अमितस्त्विति मारणादिव्यतिरिक्तार्थकस्य घाटादिकस्य हेतुमण्यन्तस्य ज्ञानियोगे इति चौरादिकण्यन्तस्य च मित्वाभावेन उपधाह्रस्वाभावात् सनिवन्तर्ध इत्यत्र ज्ञपि ग्रहणेन अग्रहणात् नित्यमेव इडिति भावः तदाह जिज्ञापयिषति इति। एवमेवम् अयमपि मुख्यः विषयः अस्ति। अत्र तु ज्ञापि इत्येव धातुः इति स्मर्तव्यं। समीचीनम्, अस्तु। तर्हि ततः ज्ञापि इत्यस्मात् सन् ज्ञापि ज्ञापि स ज्ञापि स ज्ञ ज्ञापि स हलादिशेषः ज ज्ञापि स इति हलादिशेषः यद्यपि पूर्वमेव कर्तव्यः। ततः अभ्यास इत्थं जिज्ञापि स नैव सनः इडागमः भवति खलु। अत्र जिज्ञापि इस गुणः, जिज्ञापे इस अयादेशः, जिज्ञापयिष षत्वं, जिज्ञापयिष। अस्य रूपाणि वदामः। अस्यापि णिचश्च इति नियमात् पूर्ववत्सनः इति च नियमात् उभयपदित्वं भवति। अतः लटिपरस्मैपदपक्षे जिज्ञापयिषति जिज्ञापयिषतः जिज्ञापयिषन्ति, जिज्ञापयिषसि जिज्ञापयिषतः जिज्ञापयिषतः, जिज्ञापयिष्यामि जिज्ञापयिषावः जिज्ञापयिषामः आत्मनेपदपक्षे। जिज्ञापयिषते जिज्ञापयिषयते जिज्ञापयिषन्ते, जिज्ञापयिषसे जिज्ञापयिषध्वे नैव जिज्ञापयिषसे जिज्ञापयिषयथे जिज्ञापयिषध्वे, जिज्ञापयिषे जिज्ञापयिषावहे जिज्ञापयिषामहे। लिटि जिज्ञापयिषाञ्चकार जिज्ञापयिषाञ्चक्रतुः जिज्ञापयिषाञ्चक्रुः, जिज्ञापयिषाञ्चकर्थ जिज्ञापयिषाञ्चक्रतुः जिज्ञापयिषाञ्चक्र, जिज्ञापयिषाञ्चकार जिज्ञापयिषाञ्चक्रुव जिज्ञापयिषाञ्चक्रुम। भुविलिटि जिज्ञापयिषां बभूव जिज्ञापयिषां बभूवतुः जिज्ञापयिषां बभूवुः, जिज्ञापयिषां बभूविथ जिज्ञापयिषां बभूवथुः जिज्ञापयिषां बभूव, जिज्ञापयिषां बभूव जिज्ञापयिषां बभूविव जिज्ञापयिषां बभूविम। असिलिटि जिज्ञापयिषामास जिज्ञापयिषामासतुः जिज्ञापयिषामासुः, जिज्ञापयिषामासिथ जिज्ञापयिषामासथुः जिज्ञापयिषामास, जिज्ञापयिषामास जिज्ञापयिषामासिव जिज्ञापयिषामासिम। ततः लुटि जिज्ञापयिषिता नाम लुटि नाम लिटि आत्मनेपदपक्षे अपि वक्तव्यानि खलु। जिज्ञापयिषाञ्चक्रे जिज्ञापयिषाञ्चक्राते जिज्ञापयिषाञ्चक्रिरे, जिज्ञापयिषाञ्चक्रिषे जिज्ञापयिषाञ्चक्राते जिज्ञापयिषाञ्चक्रिढ्वे, जिज्ञापयिषाञ्चक्रे जिज्ञापयिषाञ्चक्रुवहे जिज्ञापयिषाञ्चक्रिमहे। बहुलिटि नैव लुटि परस्मैपदपक्षे जिज्ञापयिषिता जिज्ञापयिषितारौ जिज्ञापयिषितारः, जिज्ञापयिषितासि जिज्ञापयिषितास्थः जिज्ञापयिषितास्थः, जिज्ञापयिषितास्मि जिज्ञापयिषितास्वः जिज्ञापयिषितास्मः आत्मनेपदपक्षे। जिज्ञापयिषितासे जिज्ञापयिषितासाथे जिज्ञापयिषिताध्वे, जिज्ञापयिषिताहे जिज्ञापयिषितास्वहे जिज्ञापयिषितास्महे। लृटि परस्मैपदपक्षे जिज्ञापयिषिष्यति जिज्ञापयिषिष्यतः जिज्ञापयिषिष्यन्ति, जिज्ञापयिषिष्यसि जिज्ञापयिषिष्यथः जिज्ञापयिषिष्यथ, जिज्ञापयिषिष्यामि जिज्ञापयिषिष्यावः जिज्ञापयिषिष्यामः आत्मनेपदपक्षे। जिज्ञापयिषिष्यते जिज्ञापयिषिष्येते जिज्ञापयिषिष्यन्ते,
जिज्ञापयिशिष्यसे जिज्ञापयिशिष्येथे जिज्ञापयिशिष्यध्वे जिज्ञापयिशिष्ये जिज्ञापयिशिष्यावहे जिज्ञापयिशिष्यामहे लोटि परस्मैपदपक्षे जिज्ञापयिषतु जिज्ञापयिषतु जिज्ञापयिषतात् जिज्ञापयिषतां जिज्ञापयिषन्तु जिज्ञापयिष जिज्ञापयिषतात् जिज्ञापयिषतं जिज्ञापयिषत जिज्ञापयिषाणि जिज्ञापयिषाव जिज्ञापयिषामः आत्मनेपदपक्षे जिज्ञापयिषतां जिज्ञापयिषयतां जिज्ञापयिषन्तां जिज्ञापयिषस्व जिज्ञापयिषयथां जिज्ञापयिषध्वं जिज्ञापयिषै जिज्ञापयिषावहै जिज्ञापयिषामहै ततः लङि परस्मैपदपक्षे अजिज्ञापयिषत् अजिज्ञापयिषताम् अजिज्ञापयिषन् अजिज्ञापयिषः अजिज्ञापयिषतम् अजिज्ञापयिषता अजिज्ञापयिषम् अजिज्ञापयिषाव अजिज्ञापयिषामः ततः आत्मनेपदपक्षे अजिज्ञापयिषत अजिज्ञापयिषयताम् अजिज्ञापयिषन्त अजिज्ञापयिषथाः अजिज्ञापयिषयथाम् अजिज्ञापयिषध्वम् अजिज्ञापयिषे अजिज्ञापयिषावहि अजिज्ञापयिषामहि ततः विधिलिङि परस्मैपदपक्षे जिज्ञापयिषे जिज्ञापयिषयतां जिज्ञापयिषेयुः जिज्ञापयिषेः जिज्ञापयिषेतं जिज्ञापयिषेत जिज्ञापयिषे जिज्ञापयिषावहे नैव जिज्ञापयिषेयं जिज्ञापयिषेव जिज्ञापयिषेम आत्मनेपदपक्षे जिज्ञापयिषेत जिज्ञापयिषेयातां जिज्ञापयिषेरन् जिज्ञापयिषेथाः जिज्ञापयिषेयाथां जिज्ञापयिषेध्वं जिज्ञापयिषेय जिज्ञापयिषेवहि जिज्ञापयिषेमहि ततः आशीलिङ्गे परस्मैपदपक्षे जिज्ञापयिष्यात् जिज्ञापयिष्यास्तां जिज्ञापयिष्यासुः जिज्ञापयिष्याः जिज्ञापयिष्यास्तं जिज्ञापयिष्यास्त जिज्ञापयिष्यासं जिज्ञापयिष्यास्व जिज्ञापयिष्यास्म आत्मनेपदपक्षे जिज्ञापयिषीषीष्ट जिज्ञापयिषीषीयास्तां जिज्ञापयिषीषीरन् जिज्ञापयिषीषीष्ठाः जिज्ञापयिषीषीयास्तां जिज्ञापयिषीषीढ्वं जिज्ञापयिषीषीय जिज्ञापयिषीषीवहि जिज्ञापयिषीषीमहि ततः लुङि परस्मैपदपक्षे अजिज्ञापयिषीत् अजिज्ञापयिशिष्टाम् अजिज्ञापयिशिष्टा नैव बहुवचने अजिज्ञापयिशिशुः मध्यमपुरुषे अजिज्ञापयिषीः अजिज्ञापयिशिष्टम् अजिज्ञापयिशिष्टा अजिज्ञापयिशिष्म नैव अजिज्ञापयिशिषम् अजिज्ञापयिशिष्व अजिज्ञापयिशिष्म आत्मनेपदपक्षे अजिज्ञापयिशिष्ट अजिज्ञापयिशिषाताम् अजिज्ञापयिशिषत अजिज्ञापयिशिष्ठाः अजिज्ञापयिशिषाताम् अजिज्ञापयिषिढ्वम् अजिज्ञापयिषिषि अजिज्ञापयिषिष्वहि अजिज्ञापयिषिष्महि लृङि परस्मैपदपक्षे अजिज्ञापयिषिष्यत् अजिज्ञापयिषिष्यताम् अजिज्ञापयिषिष्यन् अजिज्ञापयिशिष्यः अजिज्ञापयिशिष्यतम् अजिज्ञापयिशिष्यत अजिज्ञापयिशिष्यम् अजिज्ञापयिशिष्याव अजिज्ञापयिशिष्याम आत्मनेपदपक्षे अजिज्ञापयिशिष्यत अजिज्ञापयिशिष्येताम् अजिज्ञापयिशिष्यन्त अजिज्ञापयिशिष्यथाः अजिज्ञापयिशिष्येथाम् अजिज्ञापयिशिष्यध्वम् अजिज्ञापयिशिष्ये अजिज्ञापयिशिष्यावहि अजिज्ञापयिशिष्यामहि इति इमानि अत्र रूपाणि लब्धानि भवन्ति सम्यक् अधुना आगच्छामः अन्तिमः धातुः यः सूत्रे पठितः सन् इति कथयति सनधातोः सनि आहा इति
वस्तुतः धातुः कः एषः षणसम्भक्तौ इति पूर्वं पठितः खलु कस्मिन् गणे इति चेत् भ्वादिगणे एव अयं धातुः पठितः अस्ति। अस्तु कथयति तत्रैव धात्वादेशः सः इत्यनेन तत्र सत्वं भवति खलु अतः सन् इति लभ्यते। कथयति सन् धातोः सनि आह जनसनेत्यात्वं मूले जनसन इति आत्वम् इत्यस्ति समीचीनम्। कथयति नकारस्य इति शेषः इति अपि च विकल्पेन एतेन आत्वं विधीयते इत्यपि स्मर्तव्यम्। जनसनखनान् सञ्चलोः इति भवति वस्तुतः सूत्रं। तत्र जनसनखनान् तदेव तत्र आत्वं नाम आकारान्तादेशः भवति सनिझलादौ क्ङिति इति तत्र सूत्रस्य अर्थः अस्माभिः पूर्वं दृष्टः वर्तते। समीचीनम्। अस्तु तर्हि रूपं साध्यते आत्वपक्षे रूपं साध्यते सिषा सति। कथयति व्याख्याता आत्वे कृते सा इत्यस्य खलु सन् नकारस्य आत्वं स आ सवर्णदीर्घः सा इति जायते खलु। कथयति द्वित्वे अभ्यास नाम सा खलु। अपि च इडभावपक्षे इदमस्ति सा स अभ्यासस्य ह्रस्वे स अत इत्वे एवं खलु। केन तनिपति दरिद्रादिभ्यः सनो वा इडवाच्यः। अस्तु एतेन तु नैव एतत्तु अन्यः विषयः वर्तते। परन्तु अतः इत्वं यद् उक्तम् अस्ति खलु तद् इत्वं केन वा न वा? आम् नाम अभ्यासस्य अतः इत्वेति अभ्यासस्य ह्रस्वे अतः इत्वे नाम सन्यतः इति तावदेव खलु। किं का स्थितिः जाता सि सा स एवं खलु। सि सा स षत्वेरो नाम सिषा सा इति सन्नन्तः धातुः अत्र सम्पन्नः भवति इति भावः। एवं खलु। अग्रे कथयति न च स्तौत्रिण्योरेव षण्यभ्यासात् इति नियमान् ष इति शङ्क्यं सनः षत्वे सत्येव तत्प्रवृत्तेः इति उच्यते। इति पूर्वम् इदं नाम तत्सूत्रम् यद्यपि अग्रे पठनीयं वर्तते पूर्वं कश्चन विचारः अस्मिन् सन्दर्भे प्रवृत्तः भवतु। तर्हि आत्वपक्षे इडभावपक्षे च रूपम् इदम् अस्माभिः अवलोक्यमानं वर्तते। समीचीनम्। तत्र लटि परस्मैपदरूपाणि एव अत्र भविष्यन्ति पूर्वोत्सनः इति कृत्वा यतोहि मूलधातुः अपि परस्मैपदी एव। सिषासति सिषासतः सिषासन्ति सिषाससि सिषासत्थः सिषासथः सिषासामि सिषासावः सिषासामः भुविलिटि नैव लिटि क्रीं लिटि सिषासाञ्चकार सिषासाञ्चक्रतुः सिषासाञ्चक्रतुः सिषासाञ्चक्रुः सिषासाञ्चकर्थ सिषासाञ्चक्रतुः सिषासाञ्चक्र सिषासाञ्चकार सिषासाञ्चक्र सिषासाञ्चक्रिव सिषासाञ्चक्रिम भुविलिटि सिषासां बभूव सिषासां बभूवतुः सिषासां बभूवुः सिषासां बभूविथ सिषासां बभूवथुः सिषासां बभूव सिषासां बभूव सिषासां बभूविव सिषासां बभूविम असिलिटि सिषासां मासा सिषासां मासतुः सिषासां मासुः सिषासां मासिथ सिषासां मासथुः सिषासां मासा सिषासां मास सिषासां मासिव सिषासां मासिम लुटि परस्मैपदपक्षे क्षन्तव्य परस्मैपदरूपाणि एव सन्ति। सिषासिता सिषासितारो सिषासितारः सिषासितासि सिषासितास्तः सिषासितास्था सिषासितास्मि सिषासितास्तः सिषासितास्मः लृटि सिषासिष्यति सिषासिष्यतः सिषासिष्यन्ति सिषासिष्यसि सिषासिष्यथः सिषासिष्यथ
सिषा शिष्यामि सिषा शिष्यावः सिषा शिष्यामः लोटि सिषासतु सिषासतात् सिषासतां सिषासन्तु सिषास सिषासतात् सिषासतं सिषासत सिषासानि सिषासाव सिषासाम लङि असिषासत् असिषासताम् असिषासन् असिषासः असिषासतम् असिषासत असिषासम् असिषासाव असिषासाम विधिलिङ्गि सिषासेत् सिषासेतां सिषासेयुः सिषासेः सिषासेतुं सिषासेत सिषासेयं सिषासेव सिषासेम आशिलिङ्गि शिष्यास्यात् शिष्यास्तां शिष्यासुः शिष्यास्था नैव शिष्यास्याः शिष्यास्यास्तं शिष्यास्यास्त शिष्यास्यासं शिष्यास्यास्त शिष्यास्यास्म लुङि असिषासीत् असिषासिष्टाम् असिषासिषुः असिषासीः असिषासिष्टम् असिषासिष्ट असिषासिषम् असिषासिष्व असिषासिष्म लृङि असिषासिष्यत् असिषासिष्यताम् असिषासिष्यन् असिषासिष्यः असिषासिष्यतम् असिषासिष्यत असिषासिष्यम् असिषासिष्याव असिषासिष्याम इति इमानि अत्र रूपाणि भवन्ति सिसनिषति व्याख्याता कथयति इट्पक्षे त्वाः सिसनिषति कथयति अत्र जनसनखनान् सञ्चरोऽग्नीति इति आत्मं तु न सनोज्झलादित्वा भावः झलादिप्रकत्वं खलु तत्र अपेक्षितं स्तौद्रिण्योरेव इति नियमान् नश इति भावः सम्यक् सिसनिषा इति सन्नन्तः धातुः इडः पक्षे सिद्धः भवति अस्य रूपाणि वदामः तत्र लटि सिसनिषति सिसनिषतः सिसनिषन्ति सिसनिषसि सिसनिषत्थः सिसनिषथः सिसनिषामि सिसनिषावः सिसनिषामः ततः लिटि सिसनिषाञ्चकार सिसनिषाञ्चक्रतुः सिसनिषाञ्चक्रुः सिसनिषाञ्चकर्थ सिसनिषाञ्चक्रतुः सिसनिषाञ्चक्र सिसनिषाञ्चकार सिसनिषाञ्चक्रिव नैव सिसनिषाञ्चकार सिसनिषाञ्चकर सिसनिषाञ्चक्रिव सिसनिषाञ्चक्रिम भुविलिटि सिसनिषां बभूव सिसनिषां बभूवतुः सिसनिषां बभूवुः सिसनिषां बभूविथ सिसनिषां बभूवतुः सिसनिषां बभूव सिसनिषां बभूव सिसनिषां बभूविव सिसनिषां बभूविम असिलिटि सिसनिषामास सिसनिषामासतुः सिसनिषामासुः सिसनिषामासिथ सिसनिषामासतुः सिसनिषामास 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 मासिव सिसनिषामासिम लुटि सिसनिषिता सिसनिषितारौ सिसनिषितारः सिसनिषितासि सिसनिषितास्थः सिसनिषितास्थ सिसनिषितास्मि सिसनिषितास्वः सिसनिषितास्मः लृटि सिसनिशिष्यति सिसनिशिष्यतः सिसनिशिष्यन्ति सिसनिशिष्यसि सिसनिशिष्यथः सिसनिशिष्यथः सिसनिशिष्यामि सिसनिशिष्यावः सिसनिशिष्यामः लोटि सिसनिषतु सिसनिषतात् सिसनिषतां सिसनिषन्तु सिसनिष सिसनिषतात् सिसनिषतं सिसनिषत सिसनिषाणि सिसनिषाव सिसनिषाम एवं खलु ततः लङि असिसनिषत् असिसनिषताम् असिसनिषन् असिसनिषः असिसनिषतम् असिसनिषत असिसनिषम् असिसनिषाव असिसनिषाम विधिलिङ्गि सिसनिषेत् सिसनिषेतां सिसनिषेयुः सिसनिषेः सिसनिषेतं सिसनिषेत सिसनिषेयं सिसनिषेव सिसनिषेम
आशीलिङ्गि सिसनिष्यात् सिसनिष्यास्तां सिसनिष्यासुः सिसनिष्याः सिसनिष्यास्तं सिसनिष्यास्ता सिसनिष्यासं सिसनिष्यास्व सिसनिष्यास्म लुङि असिसनिषीत् असिसनिशिष्टाम् असिसनिशिशुः असिसनिषीः असिसनिशिष्टम् असिसनिशिष्टा असिसनिशिषि नैव असिसनिशिष्म नैव असिसनिषम् असिसनिषम् असिनिशिषाव असिनिशिषाम एवं खलु लृङि असिसनिशिष्यत् असिसनिशिष्यताम् असिसनिशिष्यन् असिसनिशिष्यः असिसनिशिष्यतम् असिसनिशिष्यत असिसनिशिष्यम् असिसनिशिष्याव असिसनिशिष्याम इति सनिमन्तर्ध इत्यादिसूत्रस्य अधुना सन्दर्भः समाप्तिं गतः। इदानीम् इतोपि त्रयः धातवः तादृशः अग्रे परिगण्यमानाः वर्तन्ते येभ्यः परतः सनः विकल्पेन इड् भवतु। तदर्थं तत्र अग्रे वार्तिकमुच्यते तनिपतिदरिद्रातिभ्यः सनो वा इड्वाच्यः इति। नाम एभ्यः परतः यद्यपि इड् भवत्येव आर्धातुकस्य इडबलादेः इत्यादिकं, परन्तु एतेन विकल्पेन इड् विधीयते। एतेन वार्तिकेन तनिपतिदरिद्राति एतेभ्यः त्रिभ्यः सनः विकल्पेन इड् विधीयते। अतः व्याख्याता कथयति किं प्राप्तविभाषेयम्। एषा प्राप्तविभाषा अस्ति। प्राप्तं कार्यं यत्र विकल्प्यते, यया विभाषया विकल्प्यते सा विभाषा प्राप्तविभाषा इति भवति। एवं खलु। ततः प्रथमः धातुः अत्र स्वीक्रियते। कः? तनु विस्तारे इति। पूर्वं तनोति तनुतः तन्वन्ति इत्यादीनि रूपाणि पठितानि एव सन्ति विष्णुविकरणे। अतः तत्र विशेषः उच्यमानः वर्तते। तत्र प्रकृते इका एव निर्देशः कृतः अस्ति। तनिपतिदरिद्राति दरिद्राति इत्येतस्य तु ष्टिपानिर्देशः अस्ति। द्वयोः इका निर्देशः अस्ति इति चिन्तयामि। विशेषः कश्चन यदि स्यात् तर्हि पश्यामः। एवं खलु। इदानीं प्रकृते उपधादीर्घविकल्पः अपि उच्यमानः वर्तते। तदर्थं सूत्रं पठ्यते। सूत्रमस्ति तनोतेर्विभाषा इति। तनोतेः इति षष्ठ्यन्तं पदं भवति। ष्टिपानिर्देशः अस्ति अत्र सूत्रे। विभाषा इति प्रथमान्तं वर्तते। प्रथमाविभक्तेः एकवचनान्तमस्ति। मूले सूत्रार्थं प्रति व्याख्याता इङ्गितं करोति उपधाया दीर्घ इति। तत्र मूले उक्तं खलु अस्य नाम कस्य तनोतेः उपधायाः दीर्घो वा स्यात् झलादौ। तर्हि सनः इडपि विकल्पेन झलादिः सन् यदा परतः अस्ति तदा उपधा दीर्घोऽपि विकल्पेन। सम्यक्। कथमयं सूत्रार्थः पूर्यते इति कथयति व्याख्याता नोपधायाः इत्यतः नाम तद् उपधायाः इत्यनुवर्तते। ढ्रलोपे इत्यतश्च तदनुवृत्तेरिति भावः। अर्थात् ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतः दीर्घ इति अनुवर्तते। झलादौ सनि इत्यपि सूत्रार्थः कृतः खलु। कथयति अध्यनगमां सनि इत्यतस्तदनुवृत्तेरिति भावः। तत्र झलादौ इति भाष्ये स्थितमिति भावः इति उच्यते। सम्यक्। अस्तु। उपधः दीर्घपक्षे तदभावपक्षे पुनः इडभावपक्षे इटपक्षे इति एवं रूपाणि वयं सर्वाणि अपि अग्रिमे पाठे द्रक्ष्यामः।
अद्यतनपाठः तावत् अस्माभिः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमा अध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते सन् प्रकरणस्यास्य अस्माकं क्रमे एषः 11 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।